श्रीमहागणाधिपतये नमः। प्रणो देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्रयवतु। श्रीमहासरस्वत्यै नमः। गुरुभ्यो नमः। हरिः ओम्। सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्रपात् स भूमिं विश्वदा वृत्वा अत्यतिष्ठद्दशाङ्गुलम् पशोकुस्य मह्यमामह जीवनं च दिशो दिशा। साध्यमे कार्यामि देवाय परमात्मने त्राहि मां नरकात् दिव्यज्योतिर्नमोऽस्तु ते। ॐ ध्रुवन्ते राजा वरुणा ध्रुवन्देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम् ध्रुवेण हविषा तस्मै देवादिप्रपन्न अयं च ब्रह्मणस्पतिः। शुभमुहूर्तस्तु। मुहूर्तकाले सूर्यादीनां नवानां ग्रहाणामत्यन्तानुकूल्यता फलसिद्धिरस्तु। पुरुषः पादस्य विश्वाभूतानि त्रिपादस्यामृतं दिवे त्रिपादोर्ध्वपदैत्पुरुषः पादस्येह भवात् पुनः तदा विश्वञ्चक्रामतो शासनानशने अभि तस्माद्विराजजायत विराजो अधिपुरुषः सुजातोऽज्जरिश्चद पश्चाद्भूमिमथो पुरः यत्पुरुषेण हविषा देवा यज्ञमतन्वत वसन्त अस्यासीराज्यं ग्रीष्म इत्थः यज्ञं तन्वानाः अबद्धं परुषं पशुं तं यज्ञं बर्हिष प्रोक्षन्न पुरुषं जातमग्रतः तेन देवा अयजन्त साध्यां पशोकस्सागश्चक्रे वायव्यानो आरण्यां ग्राम्याश्च ये तस्माद्यज्ञात् सर्वोदः युज्यते छन्दागुंसि युज्यते तस्मात् यजस्तस्मादजायत तस्मादश्वा अजायन्त एके चोपयाततः गावो हजग्निरे तस्मात् तस्माज्जाता अजामयः यत्पुरुषं यददुः कलिलाव्यकल्पयन् मुखं किमस्य गोबाहु गावोरोपादामुच्चये ब्राह्मणास्य मुखमासीत् बाहुराजन्यकृतः ऊरु तदस्य यद्वैश्यः मध्यागं शूद्रो अजायत चन्द्रमा मनसो जातः चक्षुः सूर्यो अजायत मुखादिन्द्रस्याग्निश्च प्राणाद् वायुरजायत नाभ्या आसीदन्तरिक्षं शीर्षोद्यौ समवर्तत पभ्यां भूमिर्दिशस्रोत्रात् तथा लोकागम् अकल्पयन् वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसस्तु पारे सर्वाणि रूपाणि विजित्य धीरः नामानि कृत्वा विवदन् यथास्ते धाता पुरस्ताद्यमुदा जहार शक्रप्रविद्वान् प्रतिशस्वदस्सः तमेवं विद्वानमृत इह भवति नान्यः पन्थायनाय विद्यते यज्ञेन यज्ञमयजन्तदेवाः तानि धर्माणि प्रथमान्यासन् देहनाकं महिमानश्चिरन्ते यत्र पूर्वे साध्या सन्ति देवाः अभ्यसम्भूत पृथिव्यैरसाश्च विश्वकर्मणः समवर्तताधि तस्य त्वष्टा विदधद्रूपमेते तत्पुरुषस्य विश्वमाजानमग्रे वेदाहमेतं पुरुषं महान्तम् आदित्यवर्णं तमसः परस्तात् तमेवं विद्वानमृत इह भवति नान्यः पन्था विद्यते जनाय प्रजापतिः शरदि गर्भे अन्तः अजायमानो बहुधा विजायते तस्य धीरा परिजानन्ति योनिम् परमिच्छन्ति वेदसः यो देवेभ्य आतपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातः नमो ऋचाय ब्राह्मये ऋचं ब्राह्मं जनयन्तः देवा अग्रे तदब्रवन् यस्यैवं ब्राह्मणो विद्यात् तस्य देवा असन्वसे। ह्रीश्च ते लक्ष्मीश्च पत्न्यो अहोरात्रे पार्श्वे नक्षत्राणि रूपम् अश्विनौ व्याप्तम् इष्टं मनिषाणा अमं मनिषाणा सर्वं मनिषाणा तच्छय्योरावृणीमहे गातुं यज्ञाय गातुं यज्ञपतये दैवी स्वस्तिरस्तु नः स्वस्तिर्मानुषेभ्यः ऊर्ध्वं जिगात भेषजं सन्नास्त्वद्विपदे शं चतुष्पदे ॐ शान्ति शान्ति शान्तिः। ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह मामावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं विन्देयं कामस्वं पुरुषानहम् अश्वपूर्वां मृतमध्यां हस्तिनाथ प्रबोधिनीं श्रियं देवीमुपह्वये श्रीर्मा देवी जुषताम् कांसोऽस्मितां हिरण्यप्राकारां मार्द्रां जलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामयोपक्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवदुष्टामुदारां तां पद्मनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मेनस्य तां त्वां आदित्यवर्णे तपसोऽति जातो वनस्पतिस्तव वृक्षात् बिल्वः तस्य फलानि तपसानुदन्त्वमायान्तरायास्य वाक्या अलक्ष्मीः वैतुमान् देवसखकीर्तिश्च मणिना सह प्रातर्भूतास्मि राष्ट्रेऽस्मिन् कीर्तिमृद्धिं ददातु मे शुद्धिभासां ज्येष्ठां लक्ष्मीर्नाशयाम्यहम् अभूतिं समृद्धिं च सर्वान् निर्मलमे गृहात् गन्धद्वारान्तरादर्शां नित्यपुष्टां करीषिणीम् ईश्वरेकं सर्वभूतानां तां मनसः काममागोतिं वाचः सत्यमशीमहि पशूनागं रूपमन्नस्य मयि श्रेयतां यः कर्तमेन प्रजा भूता मयि सम्भव कर्तमा श्रियं वासय मे कुले मातरं पद्ममालिनीम् आपसृजन्तु स्निग्धानि चक्रे तव समे गृहे निजदेवीं मातरं श्रियं वासय मे कुले आर्द्रां पुष्करणीं पुष्टिं पिङ्गलां पद्ममालिनीं चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यकरणीं यष्टिं सुवर्णां हेममालिनीं सूर्यां हिरण्मयीं लक्ष्मीं जातवेदो ममावह तां मावह जातवेदो लक्ष्मीमनपगामिनीं यस्यां हिरण्यं प्रबोधं गावो दास्योऽस्वान् विन्देयं पुरुषानहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधके शरण्ये त्र्यम्बके देवि नारायणे नमोऽस्तुते। प्रपद्यामि सज्जा जाताय वै नमो नमः। भवे भवे नाथ भवे भवस्व मां भगवाय नमः। वामदेवाय नमः। ज्येष्ठाय नमः। श्रेष्ठाय नमः। रुद्राय नमः। कालाय नमः। कलविकरणाय नमः। बलविकरणाय नमः। बलाय नमः। बलप्रमदनाय नमः। सर्वभूतदमनाय नमः। मनोन्मनाय नमः। अघोरेभ्यो घोरेभ्यो घोर घोरतरेभ्यः सर्वेभ्यो सर्वेभ्यो नमस्ते। दिग्भीताभिवृद्धिरस्तु संपूर्ण शरीर आरोग्यता फलसिद्धिरस्तु तथास्तु। सत्याः सन्त यजमानस्य कामाः रोचना।